श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवम् यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम् रम्यजामातृयोगीन्द्रपादरेखामयं सदा तदायत्तात्मसत्तादिं रामानुजमुनिं भजे। लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तदितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। मातापिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयानाम् आद्यस्य नः कुलपतेर्वकुलाभिरामम् श्रीमत्तदङ्घ्रियुगलं प्रणमामि मूर्ध्ना। भूतं सरश्च महदाह्वय भट्टनाथ श्रीभक्तिसारकुलशेखरयोगिवाहान् भक्ताङ्घ्रिरेणुपरकालयतीन्द्रमिश्रान् श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यम्। लोकाचार्याय गुरवे कृष्णपादस्य सूनवे संसारभोगिसन्तष्टजीवजीवादवे नमः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। कावेरी पुलिनान्तराळलहरी कल्लोलमालालसत् पर्यङ्कीकृतपन्नगेश्वरतनौ निद्रानिबद्धादरम्। कस्तूरीतिलकाञ्चितं कमलजेनाराधितं श्रीसखं वस्तुस्वीकृतकौस्तुभं दिशतु नः स्वस्ति प्रशस्तं स्वतः। कावेरी पुलिनान्तराळलहरी कल्लोलमालालसत् पर्यङ्कीकृतपन्नगेश्वरतनौ निद्रानिबद्धादरम्। कस्तूरीतिलकाञ्चितं कमलजेनाराधितं श्रीसखं वस्तुस्वीकृतकौस्तुभं दिशतु नः स्वस्ति प्रशस्तं स्वतः। नतलोकपालनधिया मरुद्वृधा पुलिनं जगामनलिनं विहायया मयि सा तरङ्गयतु रङ्गिणः प्रिया करुणातरङ्गविततीरपाङ्गजा। यत्पाणिपद्मधृतकाञ्चनवेत्रवल्ली स्पन्दः सुरेन्द्रभयभञ्जनलम्पटात्मा वैकुण्ठसूरिपरिषत्प्रभुरत्नशर्म सोऽयं विकासयतु सूत्रवतीपतिर्मे। मुहुर्नत्वा मूर्ध्ना विनतविविधापत्प्रशमने शठारेः पादाब्जे मधुरकविदेवस्य शरणे। इदं याचे वाचाप्यलकवकुलालीपरिगळत् मधूलीं माधुर्यं मम वचनभङ्ग्यां स दिशतु। विकासयित्वा निगमान्तभाष्य
सिद्धाञ्जनात् कामपि दीर्घदृष्टिं प्रदर्शयाद्यः परमं पुमांसं सपातु मां संयमि सार्वभौमः कूरेश गोविन्दपदारविन्दसेवारसामोदितचित्तभूमा भट्टार्यवर्योऽपि सुखं ददातु ममाद्य वेदान्तिमुनीश्वरेण यज्जिह्वाग्रविशालरङ्गरसिका वाणी प्रवीणानिशं नृत्यन्ती द्रविडार्यसंस्कृतवपुर्दत्ते कवीनां प्रियम् लोकार्यः कलिवैरिदासगुरुरित्यन्याभिधानः समे कुर्यादुत्तरवीथिकृष्णमहिताचार्यः कलासम्पदम् अतुलः कलिवैरिदासवाणी मणिवल्लीवलनावलम्बशाखी गुरुरुत्तरवीथिका निवासी मम भद्राणि तनोतु कृष्णनामा वत्सान्ववायवरणीयपयः पयोधेः जातोदयौ जगति कौस्तुभचन्द्रबिम्बौ मन्ये जगद्विततकान्तिकलाविलासौ लोकार्यसुन्दरवरौ किल कृष्णहृद्यौ वाणी पुण्यसुधापगां षठजितस्वैरं विगाह्यादरात् आनीयामृतमत्र चक्रतुरुभौ पानीयशालात्मकम् यौवाग्भूषणदेशिकेन्द्रहृदयाभिख्यप्रबन्धद्वयम् तौ वन्दे भुवनार्यसुन्दरवरौ कृष्णात्मजौ देशिकौ मधुरिपुमहिलायाः स्फीतवीक्षा सरोजात् मधुरफणितिभृङ्गी निर्गता काचिदेषा भुवनगुरुपदाब्जध्वन्द्वनिर्यन्मरन्दान् अनुदिनमनुभूयानन्दसान्द्रा ममास्तु मणिप्रवालाञ्चितसूक्तिसूनैः विभूषिताशेषसहस्रशाखम् अकल्पयत् कञ्चन कल्पवृक्षं कृष्णक्षितौ लोकगुरूत्तमाख्यम् देवीषु पद्मनिलया दयिता बभूव भक्तेषु सोऽपि वकुलाङ्कमुनिर्वरेण्य आर्येषु निर्मलगुणस्त्वयमन्तरङ्गः रङ्गाधिपस्य नृपते जगतार्यनामा हृदयमुकुरबिम्बं यत्त्वहङ्कारपङ्कस्थगितविमलरूपं स्वोक्तिशुद्धाम्बुपूरैः भुवनगुरुवरस्तच्छोदयित्वा जनानां चिदचिदधिपतिं त्रीन् दर्शयन् भाति तत्र जनिजलधिपरीतागारलीनात्मपङ्क्त्यै त्रिविधविषयतृष्णाराक्षसी पीडितायै भुवनगुरुवरोदात् श्रीमतीं सूक्तिभूषां पवनजैव देव्यै पाणिभूषां स्वभर्तुः फणितिकिरणजालैर्मानयन् मानसाब्जं चरणमुषितदोषारूढगाढान्धकाराः अपर इव वपुष्मानं शुमालीजनानां
पदमिव भुवनार्यो भासयन् भाति विष्णोः अन्तर्विलोचनमनन्ततमो निगूढम् आलोक्य जन्तुनिवहस्य दयार्द्रचेताः उन्मीलयन्नुपहितेन रहस्त्रयार्थ दीपेन यो जयति लोकगुरुं तमीडे भुवनगुरूत्तमचतुररङ्गपुरापणिकः कलिरिपुदासवर्यकलितामलसूक्तिमणीन् गुणपणसङ्ग्रहेण निपुणाय ददाति हितान् अत पुनरेव वृत्तिमुपयान्ति विचित्रमिदम् दृढमभवदविद्यावल्लरी वासनाब्धिः समयविहितपोषा विस्तृता कर्मवृक्षे भुवनगुरुवरोक्तिप्रौढजञ्जामरुद्भिः सतरुरपहृता सा क्षेत्रिणो भग्नमूला यतिप्रवरभारती जलनिधिं प्रपीयामलं जगद्गुरुवलाहकः पटुववर्षभूमौ जलम् विकासमगमत्परं विनतसस्यपङ्क्तिस्तदा प्रवाहबहुला भवद्निगममौलिविद्यानदी पटुप्रथमदेशिकैर्विरचिताः प्रबन्धाः परे रहस्त्रयपदावली विवरणे प्रवृत्ताः परम् जगद्गुरुमुखोदिताः जगति भान्त्यमीभास्कराः भवः प्रभव सर्वरी विभवमोचनास्कराः अगम्यमहिमा जनैर्निगममौलिकान्तारभू विहाररसिको वृषक्षितिभृतो वसन्कन्दरे विभाति विमतोन्मदद्विरदकुम्भसम्भेदनक्षमोक्तिनखरो महान् स जगदार्यकण्ठीरवः विगतविषयतृष्णः कृष्णपादाश्रयात्मा द्रमिडनिगमदर्शी देशिकानां प्रधानः मधुरकविवचोभिर्माननीयो ममासौ शठरिपुरिवलोकाचार्यवर्यो विभाति चुलुकितभवसिन्धुं चित्तजक्रोधदैत्यप्रमथनपटुबुद्धिं श्रीजगद्देशिकेन्द्रं द्रविडफणितिदक्षं दक्षिणाशानिषण्णं कलशतनयमन्यं मन्यते मे मनस्त्वाम् श्रीवत्सरूपरुचिरोऽप्यरतिः प्रियाते प्रीतिर्मधुद्विषिभवप्रभवानभीतिः लोकावली विमललोचनगोचराङ्गः कृष्णात्मजस्त्वमपरः किमु मन्मथोऽसि दृष्ट्वा ते भुवनार्यसुन्दरवपुः केचिद्भवाम्भोनिधिं सन्तीर्णश्रवणामृतं तव गुणं श्रुत्वा सकृत् केचन अन्ये केऽपि सुधासहोदरगिरः पीत्वा भवन्निर्मलाः तस्मात् संस्मृतिवर्तनी क्षितितले क्षीणा बभूव क्षणात् तव चरणसरोजस्पर्शधन्यस्तु कश्चित् फणिपतिपुरबाह्योद्यानसीमानिवासी भुवनगुरुवरश्रीपद्मनाभस्य पादे विलयमगमदारान् मानवैर्दृश्यमानः
सञ्जीवनी चरणरेणुकणावलीते संसारतक्षकमुखक्षतमुग्धजन्तोः लोकार्यवर्यकरुणामृतसारणीतु संविल्लतां कलयते हृदये प्ररूढाम् शिष्येषु वाग्भूषणभूषितेषु जगद्गुरो ते करुणाभिषेकात् सकूरवंशोत्तमदासनामा मान्यो गुरूणामभवन्महिम्ना रूपं पुराणमणिभिः श्रुतिवज्रदीप्तम् पद्मापतेर्मुनिजनस्तदलञ्चकार तत्र त्वया विरचितं तु मणिप्रवालवाग्भूषणं हि नितरां भुवनार्यभाति कामं भवन्तु गुरवो विविधागमार्थविज्ञानविश्वविदिताः विहितप्रबन्धाः त्वत्सूक्तिमौक्तिकगणो यदलञ्चकाररङ्गाधिपश्रुतियुगं भुवनार्य किं तैः श्रुतिनिकरगभीरकाननान्तर्विहरणविश्रुतबुद्धिना त्वयैव प्रपदनसरणिर्विशोधिताभूत् भुवनगुरो भुवि लोकसाधनीया त्वयि विलसति रङ्गे शेषतल्पेन पुंसा जगति गुरुवरश्रीदृष्टिपूराभिषिक्ते कथमिव भुवनार्यत्वां विनान्यं भजन्ते सति दिनकरबिम्बे के प्रदीपं वहन्ति अवनसवनकर्मण्यात्मलोकस्य रङ्गी भुवनगुरुवरत्वां कल्पयित्वा समर्थम् तदनुभुजगराजोत्तुङ्गपर्यङ्गशायि रचयति सुखनिद्रां राघवाणां कुलेन्द्रः परपदनिलयोऽसौ पद्मया रङ्गनाथः पुलिनतटमवाप्य त्वां भुवं चापयित्वा चिरमभिलषितार्थं प्राप्य लोकार्यमन्ये कलयति दरहासं फुल्लवक्त्रारविन्दः बहुविधदुरितौघे मज्जतां मानवानां द्वयमनुकरयुग्मं सम्प्रसार्याञ्जसातान् तटभुवमुपनीय प्रापिताशेषविद्यान् कलयसि भुवनार्यत्वं कृपाचोदितात्मा वक्त्रेन्दोर्भुवनार्यवर्य भवतो वाणी सुधातोरणी जज्ञेष्टादशभेदपूर विहितत्राणात्मसस्यायतः एषा संस्मृतिभूरभूत्फलवती तस्मान्नदीमातृका कृष्णाम्भोदविलोकिनी किल पुराणप्रापवृद्धिं पराम् क्रोधः क्वापि पयोनिधौ निपतितः कामस्त्वनङ्गो भवत् दर्पः सर्प इव धृतं वनबिले मग्नो न दृग्गोचरः दम्बाहङ्कृतिलोभमत्सरभटाः कुत्रापि कोणे गताः जाते भूमितले विवेकमहिते लोकार्यवर्यत्वयि दयामुदमुपागमद्दमशमक्षमाभूषिताः विरक्तिरपि शोभते विमलविद्ययालङ्कृता
मुहुः सुमति संस्कृता लसति विष्णुभक्तिर्गुणाः विवेकजनकं जगद्गुरुमुपाश्रिता भान्त्यमी जगद्गुरुवरानिशं चरणसम्भृता भूसुराः मुमुक्षुजनशेखरास्त्विति न चित्रमत्रावनौ विविच्य चिदचित्प्रभुंस्तव कृपाञ्जनोऽध्यदृशा निवृत्तिपथगामिनी सपदि भामिनी काप्यभूत् चतुर्वदनसुन्दरी तव मुखारविन्दं श्रिता रमापतिपदप्रिया लसति कापि भक्तिर्हृदि विरक्तिरपि शोभते विदितनीलकण्ठाङ्गगा वधूविमुखमः कथं भुवनदेशिकत्वां जगुः जगद्गुरुवरक्षितौ क्षपितकल्मषौघां कलां चतुर्थपुरुषार्थदामपि कलौ वितत्य त्वयि कृतावतरणे पुनः कृतयुगक्रमः शोभते न कोऽपि भुवि दृश्यते नरकवर्त्मगामी नरः हृदन्तरतमः प्रभामनुभवन्ति भक्तिं परे प्रपत्तिमपि केचन प्रबलकर्मनिर्मूलिनीं जगद्गुरुवरद्वयं भवतु सिद्धिदं साधनं वयं तव पदाम्बुजस्मरणमेव मन्यामहे गुरुर्भवति देहिनां भुवनदेशिकस्यादरात् अपाङ्गलवविप्रशः परिपतन्ति यस्याङ्गके शुभानि किल तं भजन्त्यथ कलासमुज्जृम्भते भवन्ति नवसम्पदो भजति मोक्षलक्ष्मी स्वयं शृणोमि यदि वैदिकान् मखविधीन् जगद्देशिक प्रकृष्टजनसेवितान् अहमे मनः कम्पते अहेतुकदयारसैरवति दीनजीवान् मुदा रमापतिरिति त्वया रचितसूक्तिभिर्मोदते आचक्रवालमवनौ भुवनार्य सर्वेषं सन्ति मङ्गलगुणान् विबुधप्रियांस्ते तेषु त्वदीयकरुणां प्रगुणां तु मन्ये रक्षां यया कलयसे भवभीतजन्तोः सुकृतलवविहीनं शुद्धभावैर्विमुक्तं दुरितशतनिकेतं दूरयातं दयायाः पुनरपि जनमेनं वीक्षसे रक्षितुं त्वं भुवनगुरुरसीत्थं कोऽपि वात्सल्यसिन्धुः विमतकुमतिपीडा मानसे सम्प्ररूढा दृढममुमिह जीवं कृन्तति क्रूरवृत्त्या अमृतरससखीभिस्तां निवार्याशु दृग्भिः विरचय विधिशक्तं श्रीजगद्देशिकेन्द्रः दोषायेन कृता मुरारिकरुणासारापगारोधकाः शैलेन्द्राः शतशो वसन्ति न गुणस्याणोरनुर्दृश्यते लोकाचार्यजनं तमेनमलसं रक्षेद्भवांश्चेत्ततः पद्माकान्तदयादयो वरगुणास्तस्मिंस्तु तेभ्यो नमः यस्यासीत् कुलदैवतं रघुवरेणाराधितः श्रीसखः कावेरी सरिदन्तरीपनगरी वासस्थली पुण्यभूः
कृष्णो मान्यगुरुर्वरेण्यमहिमा वेदान्तविद्यानिधिः भ्राता सौम्यवरः स्वयं च भुवनाचार्योऽसि कस्ते समः कावेरीयुगलाम्बुपूरललिते पुण्यन्तरीपेऽस्म्यहम् लोकार्यो व्रजतद्विजेति वरदः प्रोवाच भक्ताय हि इत्येवं गुरुसूक्तिभिर्गुरुवरत्वामन्यमानस्त्वहं वन्दे वारणशैलशृङ्गनिलयं मद्दैवतं श्रीसखम् वेदान्तोक्तिविशोधितेषु च यतः कर्माद्युपायेषु मे शक्तिर्न प्रगुणा निषिद्धकरणैर्मुह्यन्ति वागादयः श्रीवाणीरसजीवनं शमदनं रामानुजं मद्गुरुं योगीन्द्रं भुवनार्यवीक्ष्य विमलैर्मां पालयालोकनैः प्रणम्य चरणौ तव प्रणतदेहिनां कामदौ इदं किमपि वाञ्छितं भुवनदेशिकप्रार्थये असारफणितिक्षमाचरणमद्य हित्वा मनः प्रयातु पदवीं शुभां वचनभूषणालङ्कृताम् प्रणम्य चरणौ तव प्रणतदेहिनां कामदौ इदं किमपि वाञ्छितं भुवनदेशिकप्रार्थये असारफणितिक्षमाचरणमद्य हित्वा मनः प्रयातु पदवीं शुभां वचनभूषणालङ्कृताम् इत्थं जगद्गुरुवरप्रवणेन सर्वतन्त्रस्वतन्त्रकवितार्किकसिंहनाम्ना श्रीवेङ्कटेशकविना कलितां स्तुतिं ये स्निग्धाः पठन्ति भुवि यान्ति परां श्रियं ते इत्थं जगद्गुरुवरप्रवणेन सर्वतन्त्रस्वतन्त्रकवितार्किकसिंहनाम्ना श्रीवेङ्कटेशकविना कलितां स्तुतिं ये स्निग्धाः पठन्ति भुवि यान्ति परां श्रियं ते लोकाचार्याय गुरवे कृष्णपादस्य सूनवे संसारभोगिसन्धष्टजीवजीवादवे नमः प्रणतार्थिहरांशाय प्रकृष्टगुणशालिने लीलयोद्धृतलोकाय लोकार्यगुरवे नमः वाळि उलहाशिरियन् वाழியவன் மன்னுகுலம் வாழி முடும்பயனும் மானஹரம் வாழி மனம் சூழ்ந்த பேரின்பமல்குமிகு நல்லார் இனம் சூழ்ந்திருக்குமிருப்பு ஸ்ரீமதே ரம்யஜாமாத்ருமுனீந்திராய மகாத்மனே श्रीरङ्गवासिने भूयात् नित्यश्रीर्नित्यमङ्गलम् பிள்ளலோகாச்சாரியர் திருவடிகளே சரணம் ஆழ்வாரெம்பெருமானார் ஜீயர் திருவடிகளே சரணம் ஜீயர் திருவடிகளே சரணம்